हरिः ओं नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च यक्षस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजार्थे चरणकमले चन्दनं समर्पयामि। श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षदान् समर्पयामि। अक्षन्नमीमदन्दह्यवप्रिया अधूकत अस्तोखत स्वभानवो विप्रानविष्ठयामति जोजान्विन्द्रते हरि। अक्षदान् समर्पयामि। हरिद्रादि कुङ्कुम सकल सौभाग्यद्रव्यं समर्पयामि। अहिरिव भोगैः पर्येति बाहुञ्जाय हेतिं परिबाधमानः अस्तघ्नोऽभ्यवायोनाद्विद्वान् भूमा भूमाग्गुसं परिपातुभ्यवतः। ऋतुकालोद्भव पुष्पं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मयार्तानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। पुष्पं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले उपहारनैवेद्यं निवेदयामि।